అందరికీ నమస్కారం. సాధనతో సంగీత శిఖరాలను అందుకోవడానికి సంగీత సాధనాంజలికి స్వాగతం పలుకుతోంది మీ గీతాంజలి. ఈరోజు వీడియోలో మనం అత్యంత శక్తివంతమైన మహిమాన్వితమైన ఒక గొప్ప స్తోత్రాన్ని నేర్చుకోబోతున్నాం. అదే జగద్గురువులు ఆది శంకరాచార్యుల వారు మనకు అందించినటువంటి శ్రీ లక్ష్మీ నృసింహ కరావలంబ స్తోత్రం. ఈ స్తోత్రం యొక్క శక్తి ఇంత అంత అని మనం మాటల్లో చెప్పలేం. ఈ స్తోత్రం యొక్క విశిష్టత, దీనిని పఠించడం వలన మనకు కలిగే ఫలాలు చాలా అద్భుతమైనవి, విశిష్టమైనవి, ఉత్కృష్టమైనవి. ఈ లక్ష్మీ నృసింహ కరావలంబ స్తోత్రంలో మొత్తం 25 శ్లోకాలు ఉంటాయి. 25 శ్లోకాల్లో కూడా ప్రతి శ్లోకం చివర లక్ష్మీ నృసింహ మమదేహి కరావలంబం అని ఉంటుంది. ఈ లక్ష్మీ నృసింహ మమదేహి కరావలంబం అన్న మాటే చాలా అద్భుతమైనది. ఎందుకంటే ఇక్కడ ఏమని అడుగుతున్నాం? లక్ష్మీ నృసింహ, ఓ లక్ష్మీ నరసింహ, ఓ స్వామి, మమ దేహి, నేను నిన్ను అడుగుతున్నాను, ప్రార్థిస్తున్నాను, అర్థిస్తున్నాను, యాచిస్తున్నాను. ఏమని? కరావలంబం, నీ చేతిని ఆలంబనగా నాకు నువ్వు, అంటే ఎల్లప్పుడూ కూడా నీవు నాకు తోడై ఉండి ఈ కష్టాలు, దుఃఖాలు, బాధలు, ఈ సంసార బాధలు, అన్ని రకాల బాధల నుంచి, భవబంధాల నుంచి నన్ను విముక్తుణ్ణి చేసి ఎల్లప్పుడూ కూడా నీవు నాకు తోడుగా నీడగా ఉండి నీ చేతిని నాకు అందించి నన్ను ఎల్లవేళలా సర్వకాల సర్వావస్థలయందు కరుణించి కాపాడు ఓ లక్ష్మీ నరసింహ అంటూ మనం ప్రతి శ్లోకంలో కూడా వేడుకోబోతున్నాం. ఆదిశంకరాచార్యుల వారు, ఆయన జగద్గురువులు, ఆయన అందించిన ఈ గొప్ప స్తోత్రం అంటే అది ఎంత గొప్ప మేధస్సుతో కూడిందో మనం మాటల్లో చెప్పలేం. అటువంటి గొప్ప శక్తివంతమైన స్తోత్రంతో మనం ప్రతిరోజు లక్ష్మీ నృసింహ మమదేహి కరావలంబం అంటూ ఆ స్వామిని వేడుకుంటే ఆ స్వామి దయ, ఆయన కృపా కటాక్ష వీక్షణాలు ఎల్లప్పుడూ కూడా మన మీద ఉంటాయని చెప్పడంలో ఎటువంటి సందేహం లేదు. అది అతిశయోక్తి అంతకంటే కాదు. ఇక ఈ స్తోత్రాన్ని చదువుతున్నప్పుడు కొన్ని శ్లోకాలను కొంతమంది ముందు, కొన్ని శ్లోకాలను వెనక చదువుతూ ఉంటారు. అది ఏం దోషం కాదు. ఎందుకంటే నేర్చుకునే గురువుని బట్టి, ఆ పరంపరను బట్టి కొన్ని శ్లోకాలు అటు ఇటు అవుతూ ఉంటాయి. అయితే ఈరోజు మనం ఎక్కువ మంది అనుసరించే విధానంలో, సరి అయిన విధానంలో ఈ స్తోత్రాన్ని నేర్చుకోవడానికి ప్రయత్నిద్దాం. श्रीमत्पयोनिधि श्रीमत्पयोनिधि निकेतन चक्रपाणे निकेतन चक्रपाणे भोगीन्द्र भोग भोगीन्द्र भोग मणिराजित पुण्यमूर्ते मणिराजित पुण्यमूर्ते योगीश शाश्वत योगीश शाश्वत शरण्य भवाब्धिपोत शरण्य भवाब्धिपोत लक्ष्मी नृसिंह लक्ष्मी नृसिंह मम देहि मम देहि करावलम्बम् करावलम्बम्। श्रीमत्पयोनिधि निकेतन चक्रपाणे श्रीमत्पयोनिधि निकेतन चक्रपाणे भोगीन्द्र भोगमणिराजित पुण्यमूर्ते भोगीन्द्र भोगमणिराजित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोत। योगीश शाश्वत शरण्य भवाब्धिपोत। लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्र रुद्र मरुदर्क। ब्रह्मेन्द्र रुद्र मरुदर्क। किरीटकोटि। किरीटकोटि। संघट्टिताङ्घ्रि। संघट्टिताङ्घ्रि। कमलामलकान्तिकान्त। कमलामलकान्तिकान्त। लक्ष्मीलसत्कुच। लक्ष्मीलसत्कुच। सरोरुहराजहंस। सरोरुहराजहंस। लक्ष्मी नृसिंह मम देहि। लक्ष्मी नृसिंह मम देहि करावलम्बम्। करावलम्बम्। ब्रह्मेन्द्र रुद्र मरुदर्क किरीटकोटि। ब्रह्मेन्द्र रुद्र मरुदर्क किरीटकोटि। संघट्टिताङ्घ्रि कमलामलकान्तिकान्त। संघट्टिताङ्घ्रि कमलामलकान्तिकान्त। लक्ष्मीलसत्कुच सरोरुहराजहंस। लक्ष्मीलसत्कुच सरोरुहराजहंस। लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर। संसार सागर। विशाल कराल काम। विशाल कराल काम। नक्रग्रहग्रसन। नक्रग्रहग्रसन। निग्रह विग्रहस्य। निग्रह विग्रहस्य। मग्नस्य राग। मग्नस्य राग। लसदूर्मि निपीडितस्य। लसदूर्मि निपीडितस्य। लक्ष्मी नृसिंह मम देहि। लक्ष्मी नृसिंह मम देहि करावलम्बम्। करावलम्बम्। संसार सागर विशाल कराल काम। संसार सागर विशाल कराल काम। नक्रग्रहग्रसन निग्रह विग्रहस्य। नक्रग्रहग्रसन निग्रह विग्रहस्य। मग्नस्य रागलसदूर्मि निपीडितस्य। मग्नस्य रागलसदूर्मि निपीडितस्य। लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार घोर गहने। संसार घोर गहने। चरतो मुरारे। चरतो मुरारे। मारोग्र भीकर। मारोग्र भीकर। मृगप्रवरार्दितस्य। मृगप्रवरार्दितस्य। आर्तस्य मत्सर। आर्तस्य मत्सर। निदाघनिपीडितस्य। निदाघनिपीडितस्य। लक्ष्मी नृसिंह मम देहि। लक्ष्मी नृसिंह मम देहि करावलम्बम्। करावलम्बम्। संसार घोर गहने चरतो मुरारे। संसार घोर गहने चरतो मुरारे। मारोग्र मारोग्रभीकरमृगप्रवरार्दितस्य। मारोग्रभीकरमृगप्रवरार्दितस्य। आर्तस्य मत्सरनिदाघनिपीडितस्य। आर्तस्य मत्सरनिदाघनिपीडितस्य। लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारकूपमतिघोर। संसारकूपमतिघोर। मगाधमूलम्। मगाधमूलम्। सम्प्राप्य दुःख। सम्प्राप्य दुःख। शतसर्पसमाकुलस्य। शतसर्पसमाकुलस्य। दीनस्य देव कृपया। दीनस्य देव कृपया। शरणागतस्य। शरणागतस्य। लक्ष्मी नृसिंह मम देहि। लक्ष्मी नृसिंह मम देहि करावलम्बम्। करावलम्बम्। संसारकूपमतिघोरमगाधमूलम्। संसारकूपमतिघोरमगाधमूलम्। सम्प्राप्य दुःखशतसर्पसमाकुलस्य। सम्प्राप्य दुःखशतसर्पसमाकुलस्य। दीनस्य देव कृपया शरणागतस्य। दीनस्य देव कृपया शरणागतस्य। लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारभीकर। संसारभीकर। करीन्द्रकराभिघात। करीन्द्रकराभिघात। निष्पीड्यमान। निष्पीड्यमान। वपुषः सकलार्दितस्य। वपुषः सकलार्दितस्य। प्राणप्रयाण भवभीति। प्राणप्रयाण भवभीति। समाकुलस्य। समाकुलस्य। लक्ष्मी नृसिंह मम देहि। लक्ष्मी नृसिंह मम देहि करावलम्बम्। करावलम्बम्। संसारभीकर करीन्द्रकराभिघात। संसारभीकर करीन्द्रकराभिघात। निष्पीड्यमान वपुषः सकलार्दितस्य। निष्पीड्यमान वपुषः सकलार्दितस्य। प्राणप्रयाण भवभीति समाकुलस्य। प्राणप्रयाण भवभीति समाकुलस्य। लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारसर्पविषदष्ट। संसारसर्पविषदष्ट। भयोग्रतीव्र। भयोग्रतीव्र। दंष्ट्राकराळ। दंष्ट्राकराळ। विषदग्ध। विषदग्ध। विनिष्टमूर्तेः। विनिष्टमूर्तेः। नागारिवाहन। नागारिवाहन। सुधाब्धिनिवास शौरे। सुधाब्धिनिवास शौरे। लक्ष्मी नृसिंह मम देहि। लक्ष्मी नृसिंह मम देहि करावलम्बम्। करावलम्बम्। संसारसर्पविषदष्टभयोग्रतीव्र। संसार सर्प विषदष्ट भयोग्रतीव्र दंष्ट्राकराळ विषदग्ध विनिष्टमूर्तेः दंष्ट्राकराळ विषदग्ध विनिष्टमूर्तेः नागारिवाहन सुधाब्धिनिवास शौरे नागारिवाहन सुधाब्धिनिवास सौरे लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारजालपतितस्य संसारजालपतितस्य जगन्निवास जगन्निवास सर्वेन्द्रियार्धबडिशस्थ सर्वेन्द्रियार्धबडिशस्थ झषात्मनश्च झषात्मनश्च प्रोत्तम्भित प्रचुर प्रोत्तम्भित प्रचुर तालुकमस्तकस्य तालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि लक्ष्मी नृसिंह मम देहि करावलम्बम्। करावलम्बम्। संसारजालपतितस्य जगन्निवास संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्धबडिशस्थझषात्मनश्च सर्वेन्द्रियार्धबडिशस्थझषात्मनश्च प्रोत्तम्भित प्रचुरतालुकमस्तकस्य प्रोत्तम्भित प्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारवृक्षमघ संसारवृक्षमघ बीजमनन्तकर्म बीजमनन्तकर्म शाखायुतं करण शाखायुतं करण पत्रमनङ्गपुष्पम् पत्रमनङ्गपुष्पम् आरुह्य दुःख जलधौ पतितो दयालो जलधौ पतितो दयालो लक्ष्मी नृसिंह मम देहि लक्ष्मी नृसिंह मम देहि करावलम्बम्। करावलम्बम्। संसारवृक्षमघबीजमनन्तकर्म संसारवृक्षमघबीजमनन्तकर्म शाखायुतं कर्णपत्रमनङ्गपुष्पम् शाखायुतं कर्णपत्रमनङ्गपुष्पम् आरुह्य दुःखजलधौ पतितो दयालो आरुह्य दुःखजलधौ पतितो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारदावदहनाकुल संसारदावदहनाकुल भीकरोग्र भीकरोग्र ज्वालावळीभिरभिदग्ध ज्वालावळीभिरभिदग्ध तनूरुहस्य तनूरुहस्य त्वत्पादयुग्म त्वत्पादयुग्म सरसीरुहमस्तकस्य सरसीरुहमस्तकस्य लक्ष्मी नृसिंह मम देहि लक्ष्मी नृसिंह मम देहि करावलम्बम्। करावलम्बम्। संसारदावदहनाकुलभीकरोग्र संसारदावदहनाकुल शूलभीकरोग्र ज्वालावळीभिरभिदग्धतनूरुहस्य ज्वालावळीभिरभिदग्धतनूरुहस्य त्वत्पादयुग्मसरसीरुहमस्तकस्य त्वत्पादयुग्मसरसीरुहमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारसागर संसारसागर निमज्जनमुह्यमानं निमज्जनमुह्यमानं दीनं विलोकय दीनं विलोकय विभो करुणानिधे मां विभो करुणानिधे मां प्रह्लादखेदपरिहार प्रह्लादखेदपरिहार परावतार परावतार लक्ष्मी नृसिंह मम देहि लक्ष्मी नृसिंह मम देहि करावलम्बम्। करावलम्बम्। संसारसागर निमज्जनमुह्यमानं संसारसागर निमज्जनमुह्यमानं दीनं विलोकय विभो करुणानिधे मां दीनं विलोकय विभो करुणानिधे मां प्रह्लादखेदपरिहार परावतार प्रह्लादखेदपरिहार परावतार लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारयूध संसारयूध गजसंहति सिंह गजसंहति सिंह दंष्ट्राभीतस्य दंष्ट्राभीतस्य दुष्टमतिदैत्य दुष्टमतिदैत्य भयङ्करेण भयङ्करेण प्राणप्रयाण प्राणप्रयाण भवभीतिनिवारणेन भवभीतिनिवारणेन लक्ष्मी नृसिंह मम देहि लक्ष्मी नृसिंह मम देहि करावलम्बम्। करावलम्बम्। संसारयूध गजसंहति सिंह संसारयूध गजसंहति सिंह दंष्ट्राभीतस्य दुष्टमतिदैत्य भयङ्करेण दंष्ट्राभीतस्य दुष्टमतिदैत्य भयङ्करेण प्राणप्रयाण भवभीतिनिवारणेन प्राणप्रयाण भवभीतिनिवारणेन लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारयोगी संसारयोगी सकलेप्सितनित्यकर्म सकलेप्सितनित्यकर्म सम्प्राप्य दुःख सकलेन्द्रियमृत्युनाशा सकलेन्द्रियमृत्युनाशा सङ्कल्पसिन्धु सङ्कल्पसिन्धु तनयाकुचकुङ्कुमाङ्क तनयाकुचकुङ्कुमाङ्क लक्ष्मी नृसिंह मम देहि लक्ष्मी नृसिंह मम देहि करावलम्बम्। करावलम्बम्। संसारयोगी सकलेप्सितनित्यकर्म संसारयोगी सकलेप्सितनित्यकर्म सम्प्राप्य दुःख। दुःख सकलेन्द्रिय मृत्युनाश। सम्प्राप्य दुःख सकलेन्द्रिय मृत्युनाश। संकल्प सिन्धुतनया कुच कुङ्कुमाङ्क। संकल्प सिन्धुतनया कुच कुङ्कुमाङ्क। लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह मम देहि करावलम्बम्। बद्ध्वा बद्ध्वा कशैर्यमभटा। कशैर्यमभटा। बहुभत्सयन्ति। बहुभत्सयन्ति। कर्षन्ति यत्र। कर्षन्ति यत्र। पथिपाश। पथिपाश। शतैर्यदा मां। शतैर्यदा मां। एकाकिनं परवशं। एकाकिनं परवशं। चकितं दयाळो। चकितं दयाळो। लक्ष्मी नृसिंह मम देहि। लक्ष्मी नृसिंह मम देहि। करावलम्बम्। करावलम्बम्। बद्ध्वा कशैर्यमभटा। बद्ध्वा कशैर्यमभटा। बहुभत्सयन्ति। बहुभत्सयन्ति। बद्ध्वा कशैर्यमभटा बहुभत्सयन्ति। बद्ध्वा कशैर्यमभटा बहुभत्सयन्ति। कर्षन्ति यत्र पथिपाश। कर्षन्ति यत्र पथिपाश। शतैर्यदा मां। शतैर्यदा मां। कर्षन्ति यत्र पथिपाश शतैर्यदा मां। कर्षन्ति यत्र पथिपाश शतैर्यदा मां। एकाकिनं परवशं चकितं दयाळो। एकाकिनं परवशं चकितं दयाळो। लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह मम देहि करावलम्बम्। अन्धस्य मे। अन्धस्य मे। हृतविवेक महाधनस्य। हृतविवेक महाधनस्य। चोरैर्महा। चोरैर्महा। बलिभिरिन्द्रिय। बलिभिरिन्द्रिय। नामधेयैः। नामधेयैः। मोहान्धकारकुहरे। मोहान्धकारकुहरे। विनिपातितस्य। विनिपातितस्य। लक्ष्मी नृसिंह मम देहि। लक्ष्मी नृसिंह मम देहि। करावलम्बम्। करावलम्बम्। अन्धस्य मे हृतविवेकमहाधनस्य। अन्धस्य मे हृतविवेकमहाधनस्य। चोरैर्महाबलिभिरिन्द्रिय नामधेयैः। चोरैर्महाबलिभिरिन्द्रिय नामधेयैः। मोहान्धकारकुहरे विनिपातितस्य। मोहान्धकारकुहरे विनिपातितस्य। लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मीपते कमलनाभ। लक्ष्मीपते कमलनाभ। सुरेश विष्णो। सुरेश विष्णो। वैकुण्ठ कृष्ण। वैकुण्ठ कृष्ण। मधुसूदन पुष्कराक्ष। मधुसूदन पुष्कराक्ष। ब्रह्मण्यकेशव। ब्रह्मण्यकेशव जनार्दन वासुदेव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि लक्ष्मी नृसिंह मम देहि करावलम्बं करावलम्बं लक्ष्मीपते कमलनाभ सुरेश विष्णो लक्ष्मीपते कमलनाभ सुरेश विष्णो वैकुण्ठ कृष्ण मधुसूदन पुष्कराक्ष वैकुण्ठ कृष्ण मधुसूदन पुष्कराक्ष ब्रह्मण्य केशव जनार्दन वासुदेव ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बं लक्ष्मी नृसिंह मम देहि करावलम्बम् प्रह्लाद नारद प्रह्लाद नारद पराशर पुण्डरीक पराशर पुण्डरीक व्यासाम्बरीष व्यासाम्बरीष शुकशौनक हृन्निवास शुकशौनक हृन्निवास भक्तानुरक्त परिपालन भक्तानुरक्त परिपालन पारिजात पारिजात लक्ष्मी नृसिंह मम देहि लक्ष्मी नृसिंह मम देहि करावलम्बं करावलम्बम् प्रह्लाद नारद पराशर पुण्डरीक प्रह्लाद नारद पराशर पुण्डरीक व्यासाम्बरीष शुकशौनक हृन्निवास व्यासाम्बरीष शुकशौनक हृन्निवास भक्तानुरक्त परिपालन पारिजात भक्तानुरक्त परिपालन पारिजात लक्ष्मी नृसिंह मम देहि करावलम्बं लक्ष्मी नृसिंह मम देहि करावलम्बम् एकेन चक्रमपरेण एकेन चक्रमपरेण करेण शङ्खं अन्येन सिन्धु तनयामवलम्ब्य तिष्ठन् वामेतरेण वरदाभयहस्तमुद्रा लक्ष्मी नृसिंह मम देहि लक्ष्मी नृसिंह मम देहि करावलम्बं करावलम्बम् एकेन चक्रमपरेण करेण शङ्खं एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयामवलम्ब्य तिष्ठन् अन्येन सिन्धुतनयामवलम्ब्य तिष्ठन् वामेतरेण वरदाभयहस्तमुद्रा वामेतरेण वरदाभयहस्तमुद्रा लक्ष्मी नृसिंह मम देहि करावलम्बं लक्ष्मी नृसिंह मम देहि करावलम्बम् आद्यन्तशून्यमजमव्यय आद्यन्तशून्यमजमव्यय मप्रमेयम् आदित्यरुद्र निगमादिनुतप्रभावम् त्वां बोधिजास्य। वाम्भोधिजास्य। మధులోలుపమత్తభృంగం। మధులోలుపమత్తభృంగం। లక్ష్మీ నృసింహ మమ దేహి। లక్ష్మీ నృసింహ మమ దేహి। కరావలంబం। కరావలంబం। ఆద్యంతశూన్యమజమవ్యయమప్రమేయం। ఆద్యంతశూన్యమజమవ్యయమప్రమేయం। ఆదిత్యరుద్రనిగమాదినుతప్రభావం। ఆదిత్యరుద్రనిగమాదినుతప్రభావం। త్వాంభోధిజాస్య మధులోలుపమత్తభృంగం। త్వాంభోధిజాస్య మధులోలుపమత్తభృంగం। లక్ష్మీ నృసింహ మమ దేహి కరావలంబం। లక్ష్మీ నృసింహ మమ దేహి కరావలంబం। వారాహ రామ నరసింహ। వారాహ రామ నరసింహ। రమాదికాంత। రమాదికాంత। క్రీడా విలోల విధిశూల। క్రీడా విలోల విధిశూల। సురప్రవంద్య। సురప్రవంద్య। హంసాత్మకం పరమహంస। హంసాత్మకం పరమహంస। విహారలీలం। విహారలీలం। లక్ష్మీ నృసింహ మమ దేహి। లక్ష్మీ నృసింహ మమ దేహి। కరావలంబం। కరావలంబం। వారాహ రామ నరసింహ రమాదికాంత। వారాహ రామ నరసింహ రమాదికాంత। క్రీడా విలోల విధిశూల సురప్రవంద్య। క్రీడా విలోల విధిశూల సురప్రవంద్య। హంసాత్మకం పరమహంస విహారలీలం। హంసాత్మకం పరమహంస విహారలీలం। లక్ష్మీ నృసింహ మమ దేహి కరావలంబం। లక్ష్మీ నృసింహ మమ దేహి కరావలంబం। మాతా నృసింహశ్చ। మాతా నృసింహశ్చ। పితా నృసింహః। పితా నృసింహః। భ్రాతా నృసింహశ్చ। భ్రాతా నృసింహశ్చ। సఖా నృసింహః। సఖా నృసింహః। విద్యా నృసింహో। విద్యా నృసింహో। ద్రవిణం నృసింహః। ద్రవిణం నృసింహః। స్వామీ నృసింహః। స్వామీ నృసింహః। సకలం నృసింహః। సకలం నృసింహః। మాతా నృసింహశ్చ పితా నృసింహః। మాతా నృసింహశ్చ పితా నృసింహః। భ్రాతా నృసింహశ్చ సఖా నృసింహః। భ్రాతా నృసింహశ్చ సఖా నృసింహః। విద్యా నృసింహో ద్రవిణం నృసింహః। విద్యా నృసింహో ద్రవిణం నృసింహః। స్వామీ నృసింహః సకలం నృసింహః। స్వామీ నృసింహః సకలం నృసింహః। ప్రహ్లాద మానస సరోజ। ప్రహ్లాద మానస సరోజ। విహార భృంగ। విహార భృంగ। గంగాతరంగ ధవళాంగ। గంగాతరంగ ధవళాంగ। రమాస్థితాంగ। రమాస్థితాంగ। శృంగార సంగర కిరీట। శృంగార సంగర కిరీట। లసద్వరాంగ। लसद्वराङ्ग लक्ष्मी नृसिंह मम देहि लक्ष्मी नृसिंह मम देहि करावलम्बम् करावलम्बम् प्रह्लाद मानस सरोज विहार भृङ्ग प्रह्लाद मानस सरोज विहार भृङ्ग गङ्गातरङ्ग धवलाङ्ग रमास्थिताङ्ग गङ्गातरङ्ग धवलाङ्ग रमास्थिताङ्ग शृङ्गारसङ्गर किरीटलसद्वराङ्ग शृङ्गार सङ्गर किरीट लसद्वराङ्ग लक्ष्मी नृसिंह मम देहि करावलम्बम् लक्ष्मी नृसिंह मम देहि करावलम्बम् श्रीशङ्कराचार्यरचितं श्रीशङ्कराचार्यरचितं सततं मनुष्यः सततं मनुष्यः स्तोत्रं पठेदिह तु स्तोत्रं पठेदिह तु सर्वगुणप्रपन्नं सर्वगुणप्रपन्नं सद्यो विमुक्तकलुषो सद्यो विमुक्तकलुषो मुनिवर्यगण्यो मुनिवर्यगण्यो लक्ष्मीपतेः पदमुपैति लक्ष्मीपतेः पदमुपैति स निर्मलात्मा स निर्मलात्मा श्रीशङ्कराचार्यरचितं सततं मनुष्यः श्रीशङ्कराचार्यरचितं सततं मनुष्यः स्तोत्रं पठेदिह तु सर्वगुणप्रपन्नं स्तोत्रं पठेदिह तु सर्वगुणप्रपन्नं सद्यो विमुक्तकलुषो मुनिवर्यगण्यो सद्यो विमुक्तकलुषो मुनिवर्यगण्यो लक्ष्मीपतेः पदमुपैति स निर्मलात्मा लक्ष्मीपतेः पदमुपैति स निर्मलात्मा यन्माययार्जितवपुः यन्माययार्जितवपुः प्रचुरप्रवाह प्रचुरप्रवाह मग्नार्तमर्त्य निवहेषु मग्नातमर्त्य निवहेषु करावलम्बम् करावलम्बम् लक्ष्मी नृसिंह चरणाब्ज लक्ष्मी नृसिंह चरणाब्ज मधुव्रतेन मधुव्रतेन स्तोत्रं कृतं शुभकरं स्तोत्रं कृतं शुभकरं भुवि शङ्करेण भुवि शङ्करेण यन्माययार्जितवपुः प्रचुरप्रवाह यन्माययार्जितवपुः प्रचुरप्रवाह मग्नार्तमर्त्यनिवहेषु करावलम्बम् मग्नार्तमर्त्यनिवहेषु करावलम्बम् लक्ष्मी नृसिंह चरणाब्ज मधुव्रतेन लक्ष्मी नृसिंह चरणाब्ज मधुव्रतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण स्तोत्रं कृतं शुभकरं भुवि शङ्करेण श्रीमन्नृसिंह विभवे श्रीमन्नृसिंह विभवे गरुडध्वजाय गरुडध्वजाय तापत्रयोपशमनाय तापत्रयोपशमनाय भवौषधाय भवौषधाय तृष्णादिवृश्चिक। तृष्णाधिवृश्चिक जलाग्निभुजङ्गरोग जलाग्निभुजङ्गरोग क्लेशव्ययाय हरये क्लेशव्ययाय हरये गुरवे नमस्ते। गुरवे नमस्ते। श्रीमन्नृसिंहविभवे गरुडध्वजाय श्रीमन्नृसिंहविभवे गरुडध्वजाय तापत्रयोपशमनाय भवौषधाय तापत्रयोपशमनाय भवौषधाय तृष्णाधिवृश्चिकजलाग्निभुजङ्गरोग तृष्णाधिवृश्चिकजलाग्निभुजङ्गरोग क्लेशव्ययाय हरये गुरवे नमस्ते। क्लेशव्ययाय हरये गुरवे नमस्ते। गुरवे नमस्ते। गुरवे नमस्ते। गुरवे नमस्ते। గురవే నమస్తే. ఇలా 25 శ్లోకాల్ని కూడా జాగ్రత్తగా అక్షర దోషాలు లేకుండా మేము ఎక్కడ ఒత్తులు పలుకుతున్నాం, ఏ విధంగా పలుకుతున్నాం, ఎక్కడ విడదీస్తున్నాం, వీటన్నిటినీ కూడా జాగ్రత్తగా గమనిస్తూ నేర్చుకోవడానికి ప్రయత్నించండి. మనం ఇలాంటి స్తోత్రాలు చదివేటప్పుడు మనం ఇంతకుముందు విష్ణు సహస్రనామం, లలితా సహస్రనామం, ఆదిత్య హృదయం, కనకధార స్తోత్రం, దక్షిణామూర్తి స్తోత్రం ఇవన్నీ నేర్చుకున్నప్పుడు కూడా చెప్పుకున్నాం. స్తోత్రాలు చదివేటప్పుడు పరిగెడుతున్నట్లుగా స్పీడ్గా అక్షరాలను సరిగ్గా పలకకుండా ఉచ్చరించకుండా చదవడం వల్ల, ఇలాంటి స్తోత్రాలను చదవడం వల్ల ఎటువంటి ప్రయోజనం కూడా ఉండదు. అంటే ప్రతి అక్షరాన్ని జాగ్రత్తగా పలుకుతూ చక్కగా వాటిని ఉచ్చరిస్తూ పలికినప్పుడే వీటి ఫలితం మనకు ఎక్కువగా ఉంటుంది. అంటే ఈ అక్షరాలలోనే ఒక శక్తి ఉంటుంది, ఒక శబ్దశక్తితో నిండినటువంటి మంత్రాలతో సమానమైనటువంటివి ఈ స్తోత్రాలు. కాబట్టి ప్రతి అక్షరాన్ని మనం అలా పలుకుతూ చదివితేనే దాని ఫలితం మనకు పూర్తిగా అందుతుంది. అందుకే ఏమంటారు, మనకి దీని భావం తెలిసినా తెలియకపోయినా కూడా ఈ స్తోత్రాన్ని చదివితే చాలు ఎంతో ఫలితం కలుగుతుంది అంటారు. అర్థాన్ని తెలుసుకుని చదివితే కలిగే ఫలితం ఇంకా అమోఘంగా ఉంటుంది. అయితే అర్థం తెలియకపోయినా ఈ అక్షరాలను సరిగ్గా పలుకుతూ ఉచ్చరిస్తూ ఆ శబ్దశక్తిని మనలో నింపుకుంటూ మనం ఈ స్తోత్రాలను చదివినప్పుడు కలిగే ఆనందం, ఫలితం, ఆ భగవంతుని అనుగ్రహం కూడా మనకు పరిపూర్ణంగా ఉంటుంది. కాబట్టి మీరందరూ ఒకటే రోజు అన్ని శ్లోకాలను చదివేయాలని అని కూడా లేదు. మీరు జాగ్రత్తగా సరిగ్గా సరైన పద్ధతిలో రోజుకు ఒక్క 5 శ్లోకాలను చదువుకున్నా కూడా సరిపోతుంది. కాబట్టి మీరందరూ కంగారు లేకుండా స్లోగా అన్ని అక్షరాలను పలుకుతూ ఈ స్తోత్రాన్ని జాగ్రత్తగా నేర్చుకోవడానికి ప్రయత్నించండి. మనం తర్వాత వచ్చే వీడియోలో ఈ మొత్తం శ్రీ లక్ష్మీ నృసింహ కరావలంబ స్తోత్రాన్ని ఎక్కడ బ్రేక్ లేకుండా అంతా కలిపి ఒకసారి 25 శ్లోకాలను కూడా కలిపి పాడుకుందాం. అలాగే ఈరోజు వీడియోలో మనం ఈ స్తోత్రాన్ని ఏ విధంగా పలకాలో నేర్చుకున్నాం కదా, తరువాత వీడియోలో మొత్తం స్తోత్రాన్ని కలిపి చదువుకొని ఆ స్తోత్రానికి భావాన్ని కూడా తెలుసుకోవడానికి ప్రయత్నిద్దాం. మీ అందరికీ కూడా ఈ స్తోత్రం చదువుతున్నప్పుడు దీని భావం తెలుసుకోవాలి అని అనిపిస్తే దీని అర్థాన్ని కూడా తెలియచేయమని మాకు కామెంట్స్ రూపంలో చెప్పండి. తప్పకుండా తర్వాత వీడియోలో ఈ స్తోత్రానికి ప్రతి పదానికి, ప్రతి శ్లోకానికి భావాన్ని, అర్థాన్ని, అందులో ఉన్నటువంటి అంతరార్థాన్ని తెలుసుకుంటూ తర్వాత వీడియోలో మనం చక్కగా అంతా కలిపి ఈ స్తోత్రాన్ని పాడుకుందాం. ఇక మీ అందరికీ తెలుసు కదా, ఇలాంటి వీడియోస్ మనం చూడడం మాత్రమే కాదు, ఎందుకంటే ఇలాంటి స్తోత్రాలు మన భక్తి సంపద అందరికీ అందాలి, తరువాతి తరాలకు కూడా ముందుకు వెళ్ళాలి. కాబట్టి మీరందరూ ఇలాంటి స్తోత్రాలు ఇవన్నీ మీరు చూసి ఊరుకోవడం మాత్రమే కాకుండా సంగీతం, ఇలాంటి స్తోత్రాలు ఇవన్నీ ఇష్టమున్న ప్రతి ఒక్కరికి కూడా మన సంగీత సాధనాంజలి ఛానల్ని, అలాగే సింగ్ విత్ గీతాంజలి ఛానల్ని షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ని క్లిక్ చేయండి. తరువాతి వీడియోలో మీకు చెప్పాం కదా, భావం కావాలి అని మీరు కామెంట్ చేసినట్లయితే కనుక తర్వాతి వీడియోలో మొత్తం స్తోత్రాన్ని కలిపి పాడుకుందాం. అలాగే ఈ స్తోత్రానికి భావాన్ని, అర్థాన్ని కూడా తెలుసుకుందాం. తర్వాతి వీడియోలో మళ్ళీ తిరిగి కలుసుకుందాం.